ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वदातिरदच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यं धियत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं वरं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते कृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरहो सरसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिल श्रुतिसारमेघम् अध्यात्मदीपमदिदतीर्षितां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुभयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुद स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततेन मनसा पश्यन्ति यं योगिनो यस्यादं न विदुःसुरासुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारगः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। भूतैर्महद्भिर्य इमा पुरो विभुः निर्माय चेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं कृषिष्ट भगवान् वजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अध एकोनविंशोऽध्यायः। मैत्रेय उवाच अवधार्य विरिञ्जस्य निर्व्यलीकामृतं वजः प्रकस्य प्रेमगर्भेण तदप्पाङ्गेन सोऽग्रहीत् ततः सपत्नं मुखधर चरन्दमकुतो भयं जगानोऽप्ययगुदया हनावसुरमक्षजः सा कदा तेन गदया विगता भगवत्करात् विकूर्णिता पदद्रेजे तदद्भुतमिवाभवत्। स तदा लब्धतीर्थोऽपि न बबाधे निरायुधं मानयन् समृद्धे धर्मं विश्वक्सेनं प्रकोपयन् गदायामपविद्धायां हाहाकारे विनिर्गदे मानयामास तदर्धर्मं सुनाभं चास्मरद्विभुः तं व्यग्रचक्रं दिदिपुत्राधमेन स्वपार्षदं मुख्येन विसज्जमानं चित्रावाजो तद्विद्धां खेचराणां तत्रामास्मिन् स्वस्तिते मुञ्जहीरीं सदं निशाम्यातरदाङ्गमत्ग्रदो व्यवस्थितं पद्मपलाशलोचनं विलोक्य चामर्ष परिप्लुतेन्द्रियो रुषा स्वदं दच्छदमासच्वन् कराळदंष्ट्रचक्षुर्भ्यां संचषाणो दहन्निव अभिप्लुत्य स्वगदया हदोऽसीत्याहनद्धरिं पदासव्येन तां साधो भगवान् यज्ञसूकरः लीलयामिषतः शत्रोः प्राहरद्वादहरं हसम् आह चायुधमाधस्व खडस्वत्वं जिगीर्षसि
इत्युक्तः सत्तदा भूय ताडयन् जनदद्भृशम् तां स आपततीं वीक्ष्य भगवान् समवस्थितः जग्राहलीलया प्राप्तं गुरुत्मानिव पन्यगीं स्वपौरुषे प्रतिहते हदमानो महासुरः नैषद्गदां दीयमानां हरिणा विगतप्रभकां जग्राहत्रिशिखं शूलं ज्वलज्ज्वलनलोलुपं यज्ञाय धृतरूपाय विप्रायाभिचरन् यथा तदोजसा दैत्यमहाबडार्पितं चगासदन्दक्क उदीर्णदैदधी चक्रेण चिच्छेद निशातमेनिमां हरिर्जिदाताक्ष्यपदद्रमोचिदम् वृक्नेष्वशूले बहुदारिणो हरेः प्रत्येत्य विस्तीर्णमुरो विभूतिमत् प्रवृद्धरोषस कठोरमुष्टिना नदन् प्रहृत्यान्तरदीयतासुरः तेनेतमाकदकर्तर् क्षक्तर् भगवानादिसूकरः नाकम्बदमनः क्वापि स्रजाकद इव द्विपः अधोरुदासृजन्मायां योगमायेश्वरे हरौ यां विलोक्य प्रजास्त्रत्रो मेनिरे सोपयं प्रभवरिवायवश्चद्धास्तमः पांसवरैमरयहन् बिम्भ्यो निपेतु ग्रावाणः क्षेपणै प्रहिता इव दौन्यषड्भगणाभ्रौखै सविद्युत्स्तनयत्निस्तुभिः वर्षभिः पूयकेशासृङ् विर्मूत्रास्थीनि च सकृत् गिरयः प्रत्यदृश्यन्द नानायुद्धमुजोनक दिग्वाससो यादुधान्यः शूलिन्यो मुक्तमूर्धजागा बहुभिर्यक्षरक्षोभिः पत्यश्वरदकुञ्जरैः आततायि भुरुस्तृष्टा हिंस्रावाजोऽस्ति वैशसाः प्रादुष्कृतानां मायानाम् आसुरीणां विनाशयत् सुदर्शनास्त्रं भगवान् प्रायुक्तदयिदं त्रिपात् तदादिते समभवत् सहसा हृदि वेपदुः स्मरन्त्या भर्तुरादेशं स्तनाचासृक्प्रसुश्रुवे विनष्टासु स्वमायासु भूयश्चाव्रज्य केशवं रुषोपगूहमानो मम ददृश्येव स्थितं बहिः तं मुष्टिभिर्विनिघ्नन्दं वज्रसारैदोक्षजः करेण कर्णमूलेहन् यदा त्वाष्ट्रं मरुत्पदिः स आहतो विश्वजिता ह्यवञ्जया परिभ्रमद्गात्र उदस्तलोचनः विशीर्णबाह्वं क्रीशिरोरुहोपत द्यदा नागेन्द्रो लुलितो नभस्वतां क्षितौ यशयानं तमकुण्डवर्चसं कराळदंष्ट्रं परिदंष्टदम् अजादयो वीक्ष्य शशुं सुरागदा अहो इमां को नु लभेद संस्थितिं यं योगिनो योगसमाधिनारको ध्यायं दिलिङ्गादः सदो मुमुक्षया तस्यैष दैत्य ऋषभपदाहदो मुखं प्रपश्यं स्तनुमुत्ससर्जः एतौ तौ पार्षदावस्य शापाद्यातावसद्गतिं पुनः कतिपयैस्थानं प्रपत्स्येतेह जन्मभिः देवा ऊजुः नमो नमस्ते किल यज्ञतन्दवे स्थितौ ग्रौहितमलस्त्वदमूर्तये दिष्ट्या हदोऽयं जगतामरुन्धद त्वत्पादभक्त्या वयमीश निर्वृताः मैत्रेय उवाच एवं हिरण्याक्षसमहस्य विक्रमं ससादयित्वा हरिरादिसूकरः जगामलोकं स्वमकण्ठितोत्सवं समीडितपुष्करविष्टरादिभिः मया यदानुक्तमवादिते हरेः कृतावतारस्य सुमित्रचेष्टितं यदा हिरण्याक्ष उदारविक्रमो महामृदे क्रीडनवं निराकृतः सूत उवाच इति कौशारवाक्यादाम् आश्रुत्य भगवत्कदां क्षत्तानन्दं परं लेभे महाभागवतो द्विज अन्येषां पुण्यश्लोकानाम् उद्दामयशसां सताम् उपश्रुत्य भवेन्मोदः श्रीवत्साङ्गस्य किं पुनः योगजेन्द्रं चषग्रस्तं ध्यायन्तं चरणाम्बुजं क्रोशन्दीनां करेणूनां
कृच्छ्रत्तो मोजयद्रुदम् तं सुकाराद्यं मृजुभिरनन्यशरग्नैर्नृभिः कृदाज्ञाको न सेवेद दुराराध्यमसाधुभिः यो वै हिरण्याक्षवदं महाद्भुतं विक्रीडितं कारणसूकरात्मनः शृणोति गायत्यनुमोददेञ्जसा विमुच्यते ब्रह्मवदादभिद्विजागाम् एतन्महापुण्यमलं पवित्रं धन्यं यशस्यं पदमायुषाशिषं प्राणेन्द्रियाणां युधि शौर्यवर्धनं नारायणो देगदिरङ्गशृण्वदाम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षवधो नामैकोनविंशोऽध्यायः सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द श्रीहरे नमः श्रीहरे नमः गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द